गंधां धारयामि आयने देवरायने धूर्म आरोहन्त पुष्पणीः तदाश्रपण्डरैकानि समुद्रस्य गृहाय मे अलङ्करणार्थम् अक्षतां समर्पयामि हरिद्रा कुङ्कुमविलेपनं समर्पयामि पादे विश्वेश्वरस्वामिदेवताभ्यो नमः फलपुष्पैः पूजयामि। ओं श्रीशिवो महेश्वरस्तम्भ पिनाकी शशिशेखरः वामदेवभूरोपाक्षकवर्धी निरलोहितः शङ्करशूलपानश्च कट्वाङ्गी विष्णुवल्लभः शिवविष्टाम्बिकानाथ श्रीकण्ठा भक्तवत्सलः भवस्रवस्त्रलोकेशस्य घण्टा शिवाप्रियाः उग्रः कपालिकामारी अन्धकासुरसूदनः गङ्गाधरोदराडाक्षः कालकालकृपानिधिः भीमः परशुहस्तस्य मृगपाञ्जलाग्रः कैलासवासे कवचे कठोरात्रिपरान्तकः वृषाङ्को वृषवारूढो भस्मोद्धूलितविग्रहः सामत्रयस्रमयत्रयी मूर्त्यनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हव्ययज्ञमयः सामः पञ्चवक्त्रस्वराशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यतेजसे दग्धशो गिरीशो गिरीशोणगः भुजङ्गभूषणो वृद्धो गिरिधन्वा गिरिप्रियाः कृत्यवासः पुराणादि भगवान् प्रपदादिवः मृत्युञ्जय सूक्ष्मधनुर् जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनकश्चारविक्रमः रुद्रो ऊर्वरिस्थान अहिर्विज्ञोदिगुम्बरः अष्टमोने अनेकात्मा सात्विकशुद्धविग्रहः शाश्वतः कण्डपरशो अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरः पूषुरन्नपदव्यग्रो कक्षाद्वरहरोहरः भगनेर्विदक्यक्त सहस्राक्षसहस्रपाद अभवरकृतानन्तस्तारकः परमेश्वरः। ओं श्री शिवाय नमः। చెప్పు హీరో